गंगौ गणपतये विघ्नविनाशिने स्वाहा। मुद्दुगारे यशोद मुंगिट मुत्यमु वीडु दिद्दराणि महिमल देवकी सुतुडु। मुद्दुगारे यशोद मुंगिट मुत्यमु वीडु दिद्दराणि महिमल देवकी सुतुडु। मुद्दुगारे यशोद मुंगिट मुत्यमु वीडु दिद्दराणि महिमल देवकी सुतुडु। अश्वत्थामबलिर्व्यासो हनुमाञ्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः। सप्तैतान् संस्मरे नित्यं मार्कण्डेययमदाष्टमं जीवेद्वर्षशतं सोऽपि सर्वव्याधिविवर्जितः। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। शतमानं भवति शतमानकं शतमानं भवति शतायुः शतायुर्भवति शतमानकं शतमानं भवति शतायुः शतमानमिति शतमानम् भवति शतायुः शतायुर्भवति भवति शतायुः पुरुषः पुरुषः शतायुर्भवति भवति शतायुः पुरुषः शतायुः पुरुषः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः। मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण चरणागतं कृष्ण। मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण शरण